अथ सप्तसप्ततितमोऽध्यायः। मूलनक्षत्रम् द्वितीयचरणम्। शिव उवाच पश्चिमायामयोध्यायाम् योजनानां त्रयोपरि राघवस्य पुरं यत्र वसन्ति बहवो जनाः तन्मध्ये ब्राह्मणो ह्येको योगशर्मा ततः प्रिये तस्य पत्नी समाख्याता गुणजा परमा शुभा तत्र वासोऽभवद्देवी ज्ञानवानतिपण्डितः पुरोहितो महादेवी धनाढ्यकृपणस्तथा प्रतिग्रहेण भो देवी व्ययं कुर्यात् दिने दिने तस्य भ्राता कनिष्ठश्च व्यापारकरणे रतः उभौ तौ ब्राह्मणौ देवी प्रीतिमन्तौ परस्परं ततो बहुगते काले वैरं जाते तदा शिवे स्वधनस्य विभागार्थं युद्धं जातं सुदारुणम् तदुद्देशेन भो देवी मृतो भ्राता कनिष्ठकः तद्धनं गृह्य वै स्वर्णं सर्वं पुत्राय दत्तवान् दानं नैव कृतं तेन ततो वै मरणं खलु यमदूतैर्महाघोरैर्विक्षिप्तो रक्तकर्दमे बहून्यब्दसहस्राणि भुक्तवान् नरकयातनाम् नरकान्निर्गतो देवी गर्दभत्वम् अजायत वृकयोनिस्ततो भूत्वा मानुषत्वं ततो लभत वैद्यविद्यारतो देवी कन्यावान् पुत्रवर्जितः रोगायुक्तो महादेवी सदा भिक्षारतो नरः पूर्वपापविशुद्ध्यर्थं प्रायश्चित्तं शृणुष्व मे हरिवंशं श्रवणं देवी शिवपूजनमेव च अमायां पिण्डदानं च गोदानं च विशेषतः षडक्षरं तथा मन्त्रं शुद्धं मम सुरेश्वरी जपं वै कारयामास 10,00,000 वरानने होमं वै कारयामास कुण्डे चित्रे वरानने चतुरस्रे वरारोहे तिलधान्यादितण्डुलैः प्रतिमां कारयामास भ्रातुः स्वर्णस्य वै शिवे फलं 10 प्रमाणेन मन्त्रेणानेन पूजयेत् श्रीं नमः सवित्रे देवाय वेदाङ्गपारगः पूर्वजन्मकृतं सर्वं मम पापं व्यपोहतु अज्ञानाद्वा प्रमादाद्वा भ्रातुरं शापहारतः तदर्थं गौर्मया दत्ता साध्वी भूताय ते नमः प्रतिमां पूजयित्वा तु ब्राह्मणाय ददे ततः एवं कृते विधानेन शीघ्रं पुत्रम् अवाप्नुयात् काकवन्ध्या वरं पुत्रं जनयामास भामिनी व्याधयो नाशमायान्ति तूलराशिर्यथानले इति 77तमोऽध्यायः।